नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्रस्य इन्धन ऊर्जमेखलायाम् ऐतिहासिकं विजयम् आवहन् 85 इति प्रथम इन्धनवितरणकेन्द्रं राजधान्यां दिल्लीदेशे प्रवर्तनम् आरभत। साधारण पेट्रोल् तैलमपेक्ष्य अस्य इन्धनस्य प्रति लिटर् 20 रूप्यकाणाम् ऊनत्वम् अस्तीति अस्य विशेषता। फ्लक्स् फ्यूयल् इति नाम्ना एतद् इन्धनम् उपयुज्य मारुति सुजुकी हीरो मोटोर् सङ्घश्च नूतनवाहनानि प्रवर्तनपथम् आयान्ति स्म। एथनोल् इति इन्धनमेव एतदर्थं वाहनेषु उपयुज्यते। अस्य एथनोल् तैलस्य असंस्कृत वस्तु इक्षु एव भवति। अतः जैवरीत्या एव एथनोल् द्रावकतैलं निर्माति। अतः एव इक्षु कर्षकाणां कृते कार्षिकमेखलायां बृहत् परिवर्तनम् अनेन भविष्यति। अन्तरिक्ष मलिनीकरणं च न्यूनीकर्तुं शक्यते। आगामिनि द्विवर्षाभ्यन्तरे 5,000 एथनोल् तैलवितरणकेन्द्राणि भारतम् आगमिष्यन्ति। 40 कोटि रूप्यकाणि व्ययीकृत्य सुल्तानेट् आफ् ओमान् राष्ट्रं भारतराष्ट्रेण साकं गुजरात् राज्ये 200 किलोमीटर् अगाधस्य अरब् सागरस्य अन्ते 50-400 300 मीटर् अगाध समुद्रे एव निर्मातुं पद्धतिः आविष्करोति। एतद्वारा प्रतिदिनं 3.1 कोटि क्यूबिक् मीटर् वातकं भारतराष्ट्रम् आगच्छेत्। 35 वर्षाणि यावत् प्रतीक्षमाणा इयं पद्धतिः मिडिल् ईस्ट् इण्डिया डीप् वाटर् पैप्लैन् इति नाम्ना जानीयात्। होर्मुस् समुद्रधुनिं विरुध्य विभावनं कृता इयं पद्धतिः 5 प्रभृति 7 वर्षाभ्यन्तरे पूर्तीकरिष्यति इति भारत ओमान् प्रतिनिधयः वाग्दानं कुर्वन्ति। धन्यवादः।